एते गन्धस्मै मुकुन्दाय नमः एते गन्धस्मै ईशानाय नमः एते गन्ध पुरन्दराय नमः एते गन्धस्मै ब्रह्मणे नमः एते गन्धस्मै भविष्यप्राय नमः एते गन्धस्मै इन्द्रवे नमः ओम एते गन्धस्मै आकाशप्रादिपितोदात्मो नमः एते गन्धस्मै क्षेताय नमः एते गन्धस्मिताय नमः एते गन्धवरुणाय नमः एते गन्धस्मै कृष्णाय नमः एते गन्धस्मै धूम्राय नमः एते गन्धस्मै ओम तीव्राय नमः एते गन्धस्मै नमः एते गन्धस्मै रुचिराय नमः एते गन्धस्मै जालिन्यै नमः एते गन्धस्मै वर्णयोगपीठाय नमः एते गन्धस्मै ओम वामाय नमः ज्येष्ठाय नमः रुद्राय नमः अंबिकाय नमः एते मनसाय नमः ओम वायुशर्मी तुष्णाकर्मेन्दुपालोचना वैष्णव शरण संयुक्तं गिरवावशममृताम् ओम भागेश्वरी मितुस्नाकर्मेन्दुपालोचना वैष्णव संयुक्तं गिरवावशममृताम् एते गन्धस्मै भागेश्वरी भागेश्वर्यै नमः ओम बहुषात् ओम फट